हेलो नमस्कार प्रणाम जय माता दी हर हर महादेव। मैं सिंगर मौसम यादव आप सभी को दिल से प्यार भरा नमस्कार करती हूँ। और आज दुर्गा पूजा का कलश स्थापन था, तो दुर्गा पूजा का ढेर सारे शुभकामनाएं आप सभी को। और आज किए हैं तो चलिए जा रहे हैं करने के लिए। अभी पंडित जी शुरू कर रहे हैं, चंदन उंदन कर दिए हैं, उसके बाद शुरू करेंगे। तो चलिए देखिए कैसे पूजा करते हैं। और आप लोग को दुर्गा पूजा के मेरे तरफ से ढेर सारे शुभकामनाएं और इसी तरह अपना प्यार आशीर्वाद बढ़ाते रहिए। वर्चो अग्नि वर्चो सूर्य स्वाहा शांतिपूर्ण कलश गणेशाय कलश में सजा के चावल एकमुखतम राम लक्ष्मण अंजनी सुत हनुमान एकमुखतम शासित राम लक्ष्मण अंजनी सुत हनुमान तीनों वेद बन कुल के चंदनम लेपनम शशित राम लक्ष्मण अंजनी सुत हनुमान पुष्पम चंदनम लेपनम शशित राम लक्ष्मण अंजनी सुत हनुमान वीराय नमः। इदं पुष्पम चंदनम लेपनम शशित राम लक्ष्मण अंजनी सुत हनुमान वीराय नमः। पुष्प धूप तांबुल खाभाग नैवेद्यम शशित राम लक्ष्मण अंजनी सुत श्री हनुमान शशित राम लक्ष्मण अंजनी सुत हनुमंत वीर तुझ दोषी शशित गिरीन्द्राम माया करे शंकरी गौरी करी गोपी पिंप्यवधरी पुरी सा लक्ष्मी परिपूर्ण चंद्रवदनी कंठस्थ विद्याधरी पाहिमां विशेषरी त्रिशूलो माता भगवा सुधारणी नागधारे चित्रंचा महातपा मनोबुद्धिरंकारा चिद्रूपा चिता चिति सर्वमंत्रमय सतस्य सतस्य अनन्तस्य रूपणी अनंत भावनि भाव्य दागति संभवते माता च चिंत रत्न प्रयात सर्वविद्या दक्ष दक्ष विनाशे काटंबरे प्रेधाना कालम रजने कुमार विस्मृता चा मुंडाचे बाराहे लक्ष्मी चा रुद्रमुखे काळरात्र नारायण काली विष्णु माया दलोदरे शिवदूते क्राली च अनंता परमेश्वरी कात्यायनी सावित्री दीक्षा गुरुवादिनी जय दंकुरते नित्यं दुर्गानां दशकं नाशकं विद्यं देवी दुर्गे लोके पर्वति धनं दायं सुतं जायं हयं हस्तिमे च चतुर्वरुक्षादान्तेन मूर्ते च कुमारी पूजिता तो धात्या देवी सुरेश्वरीं पूजयेत् परायं भक्त्या पतेनामृतष्टकम् तस्य सिद्धि भवेद् देवी सदैव पुण्यात्। दुर्गाष्टोत्तरं शान्तमस्तु माता भगवती की जय। ओम नमः चंडिकाय। ओम चंडिका मार्कण्डे वाच यद्गिरहं परमं लोके सर्वे शङ्करनरां येन केचिदाघाता तन्मे देव्यास्तत्सम्पूर्णं तस्मै महात्मने प्रथमं शैलपुत्रे च द्वितीये ब्रह्मचारिणी तृतीयं चन्द्रघण्टे श्रीकृष्णमन्दति चतुर्थकं पञ्चम स्कन्दमातेति महेश्वरी। शक्ति अलं च विसायनं खेटकं देवं चैव चैव कुन्तायुधत्रिशूलायं आर्यान्तो प्रति च वारुणे रक्षेतुं। भूते चितां पात्कुमारे रे नेता च भृगो मध्ये झं घण्टिका नासिके राकुला कालिका रक्षे कर्मूले तु शङ्करे नासिकायां सुगन्धा च पुत्रते च चचरिका आद्रे चामृते काला दिवायां च सर्वससि। कामक्षी सिंहुको रक्षे मे सर्वमङ्गला गिरिभायां भद्रकाली च पृष्ठदेशे दमोदरी नीलगिरिभा भैकण्ठे नीलकं नीलकुबरे स्कन्दो रक्षणे रक्षे मे वामं धारणे हस्तो दण्डे रक्षं भीता चङ्गलेके च नखाङ्गखेलेश्वरी रक्षे मे रक्षे कुलेश्वरी हस्तं रक्षे महादेवी मानशोक विनाशने रोमे कोवि कोवेरी ताचं भागेश्वरी तथा रक्तमञ्जा सम्मासा स्थितिराशि पार्वती तन्त्राणि कालरात्रि च पीठं च मुक्तेश्वरी पाङ्गपति पाङ्केशो रक्षेत क्षत्रियेश्वरी तथा अहङ्कार मनोबुद्धि रक्ष मे गर्भधारणे। अवतारं संसारे सारं भुजगेन्द्र सदा वसन्तं हृदयविन्दे भवं भवानि भवं भवानि सदा भवं भवा। तो अब पूजा खत्म हो गया है। चलिए आप लोग इसी तरह देखिए, अपना प्यार आशीर्वाद बढ़ाइए हम सभी छोटे बड़े कलाकारों के ऊपर। और अच्छा लगे तो लाइक कमेंट शेयर जरूर करिएगा और चैनल को सब्सक्राइब नहीं किए होंगे तो कर लीजिएगा। चलिए धन्यवाद।